श्री परमात्मने नमः। गुरुवायुपुराधीशं विष्णुं नारायणं हरिं वासुदेवं जगन्नाथं कृष्णं वन्दे जगद्गुरुम्। हरिः ओम्। श्रीगुरुभ्यो नमः। हरिः ओम्। శ్రీమన్నారాయణీయము దశమస్కంధ పరిచ్ఛేదము 76వ దశకము ఉద్ధవుని దౌత్యము. గత్వా సాందీపనిమథ చతుషష్టిమాత్రైరహోభిः సర్వజ్ఞస్త్వం సహ ముసలినా సర్వవిద్యా గృహీత్వా పుత్రం నష్టం యమనిలయనాదాహృతం దక్షిణార్థం దత్వా తస్మై నిజపురమగానాదయన్ పాంచజన్యం. స్మృత్వా స్మృత్వా పశుపసుదృశః ప్రేమ భారప్రణున్నాః కారుణ్యేన త్వమపి వివశః ప్రాహిణోరుద్ధవం తం. కిం చాముష్మై పరమసుహృదే భక్తవర్యాయ తాసాం భక్త్యుద్రేకం సకలభువనే దుర్లభం దర్శయిష్యన్. త్వన్మాహాత్మ్య ప్రథిమపిశునం గోకులం ప్రాప్య సాయం त्वद्वार्ताभिर्बहुसरमयामास नन्दं यशोदां. प्रातर्दृष्ट्वा मणिमयरथं शङ्किताः पङ्कजाक्ष्यः श्रुत्वा प्राप्तं भवदनुचरं त्यक्तकार्याः समेयुः. दृष्ट्वा चैनं त्वदुपमलसद्वेषभूषाभिरामं स्मृत्वा स्मृत्वा तव विलसितान्युच्चकैस्तानि तानि रुद्धालापाः कथमपि पुनर्गद्गदां वाचमोचुः. सौजन्यादीन् निजपरभिदामप्यलं विस्मरन्त्यः श्रीमन् किं त्वं पितृजनकृते प्रेषितो निर्दयेन क्वासौ कान्तो नगरसुदृशां हा हरे नाथपायाः. आश्लेषाणाममृतवपुषो हन्त ते चुम्बनानाम् उन्मादानां कुहकवचसां विस्मरेत् कान्तका वा. रासक्रीडालुलितललितं विश्लथत्केशपाशं मन्दोद्भिन्नश्रमजलकणं लोभनीयं त्वदङ्गं कारुण्याब्धे सकृदपि समालिङ्गितुं दर्शयेति प्रेमोन्मादाद्भुवनमदनत्वत्प्रियास्त्वां विलेपुः. एवं प्रायैर्विवशवचनैराकुला गोपिकास्ताः त्वत्सन्देशैः प्रकृतिमनयत्सोऽथ विज्ञानगर्भैः भूयस्ताभिर्मुदितमतिभिस्त्वन्मयीभिर्वधूभिः तत्तद्वार्ता सरसमनयत् कानिचिद्वासराणि. त्वत्प्रोद्गानैः सहितमनिशं सर्वतो गेहकृत्यम् त्वद्वार्तैव प्रसरति मिथः सैव चोत्स्वापलापाः. चेष्टाः प्रायस्त्वदनुकृतयस्त्वन्मयं सर्वमेवं दृष्ट्वा तत्र व्यमुहदधिकं विस्मयादुद्धवोऽयम्. राधाया मे प्रियतममिदं मत्प्रियैवं ब्रवीति त्वं किं मौनं कलयसि सखे मानिनी मत्प्रियेव इत्याद्येव प्रवदति सखि त्वत्प्रियो निर्जने माम्. इत्थं वादैर रमयदयं त्वत्प्रियामुत्पलाक्षीम् एष्यामिद्रागनुपगमनं केवलं कार्यभारात् विश्लेषेऽपि स्मरणदृढता सम्भवान्मास्तु खेदः. ब्रह्मानन्दे मिलति न चिरात् सङ्गमो वा वियोगः तुल्यो वा स्यादिति तव गिरा सोऽकरोन्निर्व्यथास्ताः. एवं भक्तिः सकलभुवने नेक्षिता न श्रुता वा किं शास्त्रौघैः किमिह तपसा गोपिकाभ्यो नमोऽस्तु इत्यानन्दाकुलमुपगतं गोकुलादुद्धवन्तं दृष्ट्वा हृष्टो गुरुपुरपते पाहि मामामयौघात्. श्रीहरये नमः।